ीरं महाविष्णुम् फलन्तं सर्वदोमुखम्हं भीषणं भद्रम् मृत्योर्मृत्युर्नमहम्यहम् सहस्रभस्करस्फुरत् प्रभाक्ष दुर्निरीक्षणं प्रभुज्ञक्रूरकृद्भिरण्यकस्य कोरुस्थलम् अजस्तुजाण्डगर् परप्रभृत् न रौद्रगर्जनम् उदग्र निग्रहाग्रहोग्रविग्रहा कृतिं भजे

रक्षमा दरिद्रदवि दुष्टिदृष्टिदुःखदुर्भरं हरन्नवक्र उग्रवक्रदूषणाधिव्याधिनिग्रहम् परौषदाधिमन्त्रयन्त्रतन्त्र कृत्रिमम् धनं न भजे जयत् तवक्र विक्रमक्रमक्रमक्रियाहरं स्फुरत् सहस्रविस्फुलिङ्ग भस्कर प्रभद्रद्धगल् मधेभुत्स्वरूप वृद्धवत्कृपारसामृतम् विपक्षपक्ष राक्षसाक्ष माक्ष रूक्ष वीक्षणम् सदाक्ष यत्कृपाकटाक्ष लक्ष्मलक्ष्मिवक्षसम् विचक्षणम् विलक्षणम् प्रतीक्षणम् परीक्षणम् परीक्ष वीक्ष लक्षिक्षा साक्षणं क्षमम् भजे अपूर्वशौर्यधैर्यवीर्य दुर्निवार्य दुर्गमम् अकार्यक्रुद्ध नार्यगर्वपर्वतप्रहर्य सत्प्रचार्य सर्वनिर्वीणं स नार्यकार्यभार्यवृद्धवत् दुदारवर्य प्रपत्तिप्रार्थनाभनाभिवन्दनप्रदक्षिणा न तारणाङ्गवाङ्गन स्मरज्जपस्तुभद्गदा अश्रुपूरणार्थपूर्णभक्तिपानवस्य दासकृत्क्रिया च रद्धवत् कृपा नृसिंहरक्ष माम् कराळव्र कर्कशुक्रवज्रभज्ज्वलम् उधार खट्गकुन्तरोमराङ्कुशोन्नखायुतम् महद्भयूरभग्नसञ्जलग्नदासटालकम् जगत्र मूर्चिताट्टहास चक्रवर्तिणम् भजे नवग्रहापमृत्युकण्डवास्तुरोगवृश्चिका अग्निवाडभग्निकाननाग्निशत्रुमण्डलप्रवाहक्षुत्पिपासदुःख तस्करत्रयोग दुष्प्रमाद सङ्कटाः सदा नृसिंहरक्षमा प्रभो इदं नृसिंहसंभसम्भवावतारसंस्तवं वराकळङ्गवस्य वेङ्कटाभिधानवैष्णव समर्पितोऽस्मि सर्वदा नृसिंहदास्यमुच्चया रमाङ्कयादशैलनारसिंहदेघृसन्निधौ उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वरोमुखम् नृसिंहं भीषणं भद्रम् मृत्योर् मृत्युर्नमाम्यहम् लक्ष्मी नृसिंहवरब्रह्मणे नमः जय श्री